श्रीविष्णुस्तोत्र यज्ञेशाच्युतगोविन्द माधवानन्दकेशव कृष्णविष्णो तुभ्यं विश्वात्मने नमः नमस्तु ते पुराणाय हरये विश्वमूर्तये सर्गस्थितिविनाशानां हेतवेनन्तशक्ते निर्गुणाय नमस्तुभ्यं निष्कलायामलात्मने पुरुषाय नमस्ते स्तु विश्वरूपाय ते नमः नमस्ते वासुदेवाय विष्णवे विश्वयो नये आदिमध्यन्तहीनाय ज्ञानगम्याय ते नमः नमस्ते निर्विकाराय निष्प्रपञ्चाय ते नमः भेदाभेदविहीनाय नमोस्त्वानन्दरूपिणे नमस्ताराय शान्ताय नमो प्रतिहतात्मने अनन्तमूर्तये तुव्यं नमूर्ताय नमो नमः नमस्ते परमार्थाय मायातीताय ते नमः नमस्ते परमेशाय ब्रह्मणे परमात्मने नम स्तुते सुसूक्ष महादेवाय ते नम नम शिवाय शुद्धा नमस्ते परमेषिने त्वयैव सृष्टमखिलं त्वमेव परमागतिः त्वं पिता सर्वभूतानां त्वं माता पुरुषोत्तमं त्वमक्षरं परं धाम चिन्मात्रं योमनिष्कलं सर्वस्याधारमव्यक्तं तमसः परं प्रपशन्ति परात्मानं ज्ञानदीपेन कैवलं प्रपत्ते भवतो रूपं तद्विष्णु परमं पदम् एवं स्तुवन्तं भगवान् भूतात्मा भूतभावना भुता उभाभ्यामथस्ताभ्यां पस्पर्श प्रसन्निव